प्यौचुः जयति तेऽधिकं जन्मना व्रज श्रयत इन्दिरा सस्वदत्र हि दयितदृश्यतां देक्षुतावका त्वयि धृता स्वां विचिन्वते सर्दुदासये साधुजातसा सरसिजोदरा श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरदने घ्नतो नेह किं वद विषजलाप्ययात् व्यालराक्षसात् वरसमारुताद्वेद्युतानलात् वृषमयात्मजात् विश्वतो भयात् दृशभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवा नखिल देहिना मन्तरात्मद्रे विखन सार्थितो विश्वगुप्तये सख उदेवान् सात्वतां कुले विर्चिता भयं वृष्णिदुर्यते चरणमेयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकरग्रहं व्रजजनार्तिहन् वीरयोषिता निजजनस्मया ध्वंसनस्मिता भज सखे भवत् किङ्करीस्मनो जलरुहाननं चारुदर्शया प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचे सुना कृन्धिरेच्छयम् मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करे क्षणा विधिकरीरिमा वीरमुह्यति रधरसिधुना प्याययस्वना तव कथामृतं तप्तजीवनम् कविभिरीडितं कल्मषापहम् श्रवणमङ्गलम् श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जना प्रस्थितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलम् रहसि संविदो यारिदि स्पृशा कुहकनो मना क्षोभयन्ति चलति यद्व्रजात् चारयन् पशून् ननिलसुन्दरं नाथ ते पदम् सीदतीति न कलिलतां मना कान्त गच्छति दिन परीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुः मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं सन्तमं च ते रमणनस्तने स्वर्पयादिहन् सुरतवर्धनं शोकनाशनं
स्वरित वेणुना सुष्ठु चुंबितम् इतर रागवे स्मारणं नृणाम् वितर वीरनास्ते धरामृतम् अटति यद्भवानन्निकाननम् त्रुटिर्युगायते त्वामपश्यताम् कुटिलकुन्तलम् श्रीमुखं च ते जड उदीक्षताम् पक्ष्मकृदृशाम् पतिसुतान्वया भ्रातृबान्धवा नति विलङ्घ्यते त्यञ्च्युतागता गतिविदस्तव गीतमोहिता कितवयोसिता कस्त्यजेनिसि रहसि संविदम् ऋच्छयोदयम् प्रहसिताननम् प्रेमवेक्षणम् बृहतुरस्यो वीक्षधामते मुहुरति स्पृहा मुह्यते मना व्रजवनोकसाम् व्यक्तिरङ्गते वृजिनहन्त्रलम् विश्वमङ्गलम् त्यजमनागजा नस्त्वतस्पृहात्मनाम् स्वजनहृद्रुजाम् यन्निषूदनम् यत्ते सुजातचरणाम्बुरुहं तनेषु भीतासने प्रियदधीमहि कर्कशेषु ते नाटवीमटसि तद्व्यथते न किंस्वित् कुरुपादिभिर्भ्रमदिभिर्भवदाम्युषानाम् कुरुपादिभिर्भ्रमदिभिर्भवदाम्युषानाम्। श्री कृष्णार्पणमस्तु। बोलिए कृष्ण कन्हैया लाल की जय।